नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। तत्र आनन्दस्य सातिशयत्वं लौकिकानन्दस्य वदता तत्र ब्रह्मणः यः आनन्दः स एव वस्तुतः स्वरूपभूत आनन्दः इति प्रदर्शनीयमस्ति इत्यतः एकैकस्यापि नाम मनुष्यलोकादारभ्य ब्रह्मलोकपर्यन्तं नाम हिरण्यगर्भपर्यन्तं ये आनन्दाः अनुभूयन्ते तेषां तत्र विषयजन्यत्वात् तारतम्यं प्रतिपाद्य अनन्तरम् उत्तरोत्तर आनन्दस्य अतिशयितत्वं प्रतिपाद्य ब्रह्मरूप आनन्दस्य निरतिशयत्वं प्रतिपादयितुम् अयम् आरम्भः कृतः अस्ति। तस्मिन् क्रमे इदानीं मनुष्यगन्धर्वाणाम् आनन्दपर्यन्तं वयम् आगताः। तथा च यः आशिष्ठः दृढिष्ठः बलिष्ठः युवा साधुयुवा अध्यायकः सः अपि च सः यदि राजा स्यात् तस्य पृथिवी सर्वावित्तस्य पूर्णा स्यात् तादृशः यः वर्तते राजा तस्य वस्तुतः आनन्दः मनुष्यलोके श्रेष्ठः आनन्दः। तादृश श्रेष्ठ मनुष्यगन्धर्वस्य आनन्दः तत्समः भवति। अनन्तरं यदि सः तत्र श्रोत्रियः अकामहतश्च स्यात् तदानीं तस्य शतगुणक आनन्दसमः भवति अग्रिमः देवगन्धर्वस्य। ते ये शतं मनुष्यगन्धर्वाणाम् आनन्दाः तादृश शतगुणक आनन्दः स एको देवगन्धर्वाणाम् आनन्दः। देवगन्धर्वाणाम् एकः यः आनन्दः तत्समः भवति इति तत्र वयं स्मः इदानीं। तत्र इदमुक्तं प्रथमं तु अकामहतग्रहणं मनुष्यविषयभोगकाम अनभिहतस्य श्रोत्रियस्य मनुष्यानन्दात् शतगुणेन आनन्द उत्कर्षः मनुष्यगन्धर्वेण तुल्यः वक्तव्यः इत्येवमर्थम्। प्रथमपर्याये तत्र अकामहतत्वम् इति विशेषणं न उपात्तम्। कुत इति चेत् मनुष्यविषयभोगकाम अनभिहतस्य श्रोत्रियस्य मनुष्यानन्दात् शतगुणेन आनन्दोत्कर्षः मनुष्यगन्धर्वेण तुल्यः। अर्थात् पूर्वपूर्वतनपर्यायेषु यदि प्राप्यमाणे आनन्दे यदि तेषां तत्र इच्छा न वर्तते तदानीम् अग्रिमाग्रिमभूमिषु अनुभूयमानस्य आनन्दस्य उत्कर्षः भवति। ततोपि उत्कृष्ट आनन्दं सः अनुभवति इति प्रदर्शनाय आदिम तत्र पर्याये अकामहतत्व इति विशेषणं न प्रयुक्तम्।
साधुयुवाध्यायकः इति श्रोत्रियत्व औरजनत्वे गृह्येते ते हि अविशिष्टे सर्वत्र। किन्तु इतोपि विशेषणद्वयमस्ति। साधुयुवा अध्यायकः श्रोत्रियः इत्यर्थः। तर्हि श्रोत्रियः यः वर्तते, श्रोत्रियत्वं तु सर्वत्र समानं, यतः तत्र तरतमभावः नास्ति। श्रोत्रियत्वमिति अपेक्षते एव तादृशस्य पुरुषस्यैव उत्कृष्टानन्दः प्राप्यते तत्तल्लोके। तथा च इदानीं यत् श्रोत्रियत्वं वर्तते, अव्रजनत्वं च वर्तते, तत् सर्वत्र समानम् इत्यर्थः। ते हि अविशिष्टे सर्वत्र। तथा च शास्त्रोक्तरीत्या अथवा गुरुणा उक्तरीत्या यः यद् गुरुणा उक्तं तत् पालयति, अनुपालयति, तदेव तत्र अव्रजनत्वम् इत्युच्यते। श्रोत्रियत्वम् अव्रजनत्वं च तद्वयमपि अविशिष्टं सर्वत्र। अकामः तत्त्वं तु, किन्तु अकामः तत्त्वे विशेषः। कः विशेषः? विषयोत्कर्ष अपकर्षतः सुखोत्कर्ष अपकर्षाय विशेष्यते। अर्थात् अकामः तत्त्वम् इत्युक्ते पूर्वपूर्वतनभूमौ प्राप्यमाण आनन्दे इच्छाभावः। एतावता सर्वथा इच्छाभावः इति तु नास्ति। अग्रिम नाम उत्कृष्ट, तदपेक्षया उत्कृष्ट आनन्दप्राप्तौ तस्य इच्छा भवति। तदेव अत्र अकामः तत्त्वम् इत्युक्तं, नाम पूर्वतनभूमौ प्राप्यमाण आनन्दे अकामः तत्त्वम् इत्यर्थः। तत्तु विषयोत्कर्ष अपकर्षतः। यथा यथा विषयस्य उत्कर्षः भवति अग्रिमभूमिषु, नाम देवगन्धर्वः तत्र मनुष्यगन्धर्वः, देवगन्धर्वः, एवमेव तत्र पितरः, अनन्तरम् आजानजदेवाः, कर्मदेवाः इत्येवं रूपेण उत्तरोत्तरभूमिषु आनन्दस्य विषयस्य उत्कर्ष अपकर्षौ भवतः, नाम उत्कर्षः भवति, तन्निमित्ततया सुखोत्कर्ष अपकर्षाय विशेष्यते। अर्थात् उत्तरोत्तरभूमिषु विषयाणामपि उत्कर्षः, अत एव सुखस्यापि उत्कर्षः। तत्पूर्वतनभूमिषु विषयाणाम् अपकर्षः, अत एव सुखस्यापि अपकर्षः। तत्सूचनाय अत्र विशेष्यते, नाम एतद्विशेषणं दीयते अकामः तत्त्वमिति। अतः अकामहतग्रहणं, तदर्थमेव अस्य विशेषणस्य ग्रहणं। नाम एवं रूपेण उत्तरोत्तरभूमिषु उत्कर्षत्वं, पूर्वपूर्वतनभूमिषु अपकृष्टत्वम् आनन्दस्य सूचनीयम् इत्यतः अकामहतत्वमिति विशेषणं प्रयुक्तम्। तद्विशेषतः शतगुणसुखोत्कर्ष उपलब्धेः अकामहतत्वस्य परमानन्दप्राप्तिसाधनत्वविधानार्थम्। तथा च अकामहतग्रहणं नाम तद्विशेषतः इतोपि विशेषेण तस्य विशेषणस्य किं प्रयोजनमिति चेत् शतगुणसुखोत्कर्षोपलब्धेः। एवं रीत्या उत्तरोत्तरभूमिषु, पूर्वपूर्वतनभूमौ अकामः तत्त्वम् यदि वर्तते, तर्हि उत्तरोत्तरभूमौ शतगुणसमः आनन्दः तेन लभ्यते इत्यतः अकामः तत्त्वस्य परमानन्दप्राप्तिसाधनत्वविधानार्थम्। एवमेव उत्तरोत्तरभूमिषु तस्य इच्छा भवति, तादृश उत्कृष्टानन्दं प्राप्नोति इत्यतः तद्वारा सः अन्तिमतया श्रूयमाण स एको ब्रह्मण आनन्दः इत्यत्र श्रूयमाणः यः स्वरूपभूतः आनन्दः, तमानन्दं सः परमानन्दं प्राप्नोति। तादृश परमानन्दप्राप्तिसाधनत्वम् अकामहतत्वे वर्तते इत्यतः तादृश अकामहतत्वस्य परमानन्दप्राप्तिसाधनत्वं वक्तव्यम् इत्यतः इदं विशेषणं प्रयुक्तमस्ति। व्याख्यातमन्यत् नाम तत्र श्रोत्र्यस्य च अकामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः। श्रोत्र्यस्य च अकामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः इत्यादि इत्यर्थः। तत्सर्वं नाम पुनः तत्र व्याख्यातुं किमपि नास्ति इत्यर्थः। व्याख्यातमन्यत् सरलमस्ति, व्याख्यानं विनैव ज्ञायते। तथापि तत्र मध्ये श्रूयमाणानां केषाञ्चन शब्दानाम् अर्थं विवृण्वन्ति। इदानीं मनुष्यगन्धर्वाणां यः आनन्दः तत् शतगुण आनन्देन समः भवति एकः तत्र देवगन्धर्वाणाम् आनन्दः। तत्र देवगन्धर्वाः नाम के तदुच्यते। देवगन्धर्वाः जातित एव, नाम जन्मतः एव इत्यर्थः। देवगन्धर्वाः जातित एव, जन्मतः एव इत्यर्थः। अर्थात् कल्पस्य आदौ देवलोके ये गायकत्वेन रूपेण जायन्ते ते देवगन्धर्वाः, ते देवलोकस्य गायकाः, किन्तु कल्पस्य आदावेव ते जाताः,
अतः देवगन्धर्वाः इत्युच्यन्ते। तादृशानां देवगन्धर्वाणां एकः आनन्दः इत्युक्ते 100 मनुष्यगन्धर्वाणाम् आनन्दः इत्यर्थः। देवगन्धर्वाः इति जातित एव। चिरलोकलोकानाम् इति पितॄणां विशेषः। अग्रे स एको देवगन्धर्वाणाम् आनन्दः श्रोत्रियस्य च अकामः तस्य, अर्थात् श्रोत्रियः अपि स्यात् अकामहतः अपि स्यात् तादृशस्य देवगन्धर्वस्य यः आनन्दः, ते ये 100 देवगन्धर्वाणाम् आनन्दाः, नाम तस्य शतगुणकानन्दस्य समः भवति, स एकः पितॄणां चिरलोकलोकानाम् आनन्दः। चिरलोकलोकानां पितॄणाम् एकः आनन्दः सः इत्यर्थः। तत्र चिरलोकलोकानाम् इति यद्विशेषणं तद्विशेषणं पितॄणां वर्तते। पितृ इति शब्दः विशेष्यः, तत्र चिरलोकलोकत्वं विशेषणं, तथा च चिरलोकलोकानां पितॄणाम् एकः सः आनन्दः भवति। चिरलोकलोकानां नाम चिरस्थायी लोकः येषां पितॄणां ते चिरलोकलोकाः। चिरं वसन्ति इत्यर्थः, दीर्घकालं वसन्ति ये पितरः, तेषां चिरलोकस्थायी लोकः येषां पितॄणां ते चिरलोकलोकाः। पितॄणां यः लोकः यच्च चिरस्थायी वर्तते, तादृशः यः लोकः पितॄणां, सः तत्र विद्यमानानां चिरलोकलोकानां पितॄणाम् एकः आनन्दः इत्यर्थः। श्रोत्रियस्य च अकामः तस्य, ते ये 100 पितॄणां चिरलोकलोकानाम् आनन्दाः, स एक आजानजानां देवानाम् आनन्दः। आजानजान इत्युक्ते आजान इति देवलोकः, आजान इति देवलोकस्य नाम, तथा च तस्मिन् आजाने, तस्मिन् स्वर्गलोके जाताः ये जाताः ते आजानजाः देवाः इत्युच्यन्ते। स्मार्तकर्म विशेषतः देवस्थानेषु जाताः इत्यर्थः। स्मार्तकर्म विशेषेण ते देवरूपेण सञ्जाताः वर्तन्ते इत्यर्थः। अनन्तरं आजान इति देवलोकः, तस्मिन् आजाने जाताः आजानजाः देवाः स्मार्तकर्मविशेषतो देवस्थानेषु जाताः। कर्मदेवाः, अग्रे श्रोत्रियस्य च अकामः तस्य, ते ये 100 आजानजानां देवानाम् आनन्दाः, स एकः कर्मदेवानां देवानाम् आनन्दः इत्यस्ति। कर्मदेवाः इत्युक्ते ये वैदिकेन कर्मणा अग्निहोत्रादिना केवलेन देवान् अपीयन्ति, अर्थात् उपासनारहितेन केवलेन कर्मणा इत्यर्थः। उपासना समुच्चयरहितेन इत्यर्थः। अत्र केवल इति विशेषणस्य अर्थः उपासनारहितेन केवलेन कर्मणा ये देवान् अपीयन्ति, नाम देवाः नाम चन्द्रादयः, तद् चन्द्रलोकादिकं प्राप्नुवन्ति इत्यर्थः। अपीयन्ति, लोकान् यान्ति इत्यर्थः। तथा च अत्र कर्मदेवाः नाम कर्मणा अग्निहोत्रादिना, तथा च नित्याग्निहोत्रादिना केवलेन उपासनारहितेन ये देवलोकान् प्राप्नुवन्ति वैदिकेन कर्मणा, ते कर्मदेवाः। तेषां यः आनन्दः, ये कर्मणा देवान् अपीयन्ति इत्यस्ति। ये कर्मणा देवान् अपीयन्ति, देवान् प्राप्नुवन्ति। देवाः इति 33 त्रयस्त्रिंशद्भविर्भुजः, तत्र हवींषि 33 भवन्ति, तेषां तत्र समर्पणं येषां कृते भवति ते देवाः। तथा च इन्द्रः तेषाम् अधिपतिः स्वामी। तदग्रे उच्यते स एको देवानाम् आनन्दः इति। तथा च कर्मदेवानां शतगुणकानन्देन समः भवति एकः देवानाम् आनन्दः। श्रोत्रियस्य च अकामः तस्य, ते ये 100 देवानाम् आनन्दाः, स एक इन्द्रस्य आनन्दः। तथा च 100 देवानाम् आनन्देन समः भवति इन्द्रस्य आनन्दः। कुतः? इन्द्रः देवानामपि अधिपतिः, तथा च अधिपतेः प्रकृष्टत्वम्, आनन्दस्य प्रकृष्टत्वं देवानां यः अधिपतिः स्वामी इन्द्रः तस्य। अनन्तरं श्रोत्रियस्य च अकामः तस्य, ते ये 100 इन्द्रस्य आनन्दाः, तादृश 100 इन्द्राणां ये आनन्दाः भवन्ति, तत् समः भवति एकः बृहस्पतेरानन्दः। तर्हि एकः बृहस्पतेरानन्दः इत्युक्ते बृहस्पतिः नाम देवगुरुः भवति। इन्द्रस्यापि गुरुर्भवति ब्रह्म, तथा च देवगुरुः यः बृहस्पतिः, तस्य एकेन आनन्देन समः भवति 100 देवेन्द्राणाम् आनन्दः। श्रोत्रियस्य च अकामः तस्य,
ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः ततोपि अतिशयितः आनन्दः भवति प्रजापतेरानन्दः प्रजापतिर्नाम विराट् विराट् नाम कः त्रैलोक्यशरीरः त्रैलोक्य नाम तत्र उपरि अधः मध्ये विद्यमान लोकाः त्रिलोकाः त्रैलोक्य अधिपतिः सः भवति प्रजापतिः त्रैलोक्यशरीरः तदेव तस्य शरीरं भवति इति त्रैलोक्यशरीरः विराट् ब्रह्मा ब्रह्मा इति पुल्लिङ्गे वर्तते सत्यं ज्ञानमनन्तं ब्रह्म इति नपुंसकलिङ्गे वर्तते वेदान्तप्रतिपाद्यं यत् निर्गुणं ब्रह्म तत् नपुंसकलिङ्गे वर्तते अयं च ब्रह्मा इति पुल्लिङ्गे ब्रह्मा ब्रह्माणो ब्रह्माणः हिरण्यगर्भः इत्यर्थः समष्टिव्यष्टि समष्टिरूपः नाम हिरण्यगर्भरूपः तदुभयं स प्राप्नोति रूपम् यत्र एते आनन्दभेदाः एकतां गच्छन्ति तथा च एते सर्वेऽपि आनन्दभेदाः हिरण्यगर्भस्य आनन्दभेदे तत्र एकतां गच्छन्ति स एकः प्रजापतेरानन्दः श्रोत्रियस्य च अकामः तस्य ते ये शतं प्रजापतेरानन्दाः स एको ब्रह्मणानन्दः तादृश शतप्रजापतेः शतं प्रजापतेरानन्दाः एकः ब्रह्मानन्दः भवति इति ब्रह्मानन्दस्य तुरीयत्वम् अनन्तरं सर्वातिशयत्वं च प्रतिपाद्यते तदेव उक्तं तस्यैष आनन्दः श्रोत्रियेण अव्रजिनेन अकामहतेन च सर्वतः प्रत्यक्षमुपलभ्यते तस्य एषः यः आनन्दः श्रोत्रियेण अव्रजिनेन नाम एतादृश प्रजापतेः यः आनन्दः भवति अतिशयितः सः आनन्दः केन अनुभूयते इत्युक्ते यः श्रोत्रियः वर्तते यः तत्र अकामहतः वर्तते अव्रजिनः वर्तते तेन प्रत्यक्षेण अनुभूयते तथा च श्रोत्रियेण अव्रजिनेन अकामहतेन च सर्वतः प्रत्यक्षम् उपलभ्यते तस्मादेतानि त्रीणि साधनानि इत्यवगम्यते अतः एतादृश ब्रह्मण आनन्दस्य अनुभवार्थं किं साधनीभूतम् इति चेत् तत्र श्रोत्रियत्वम् अव्रजनत्वम् अकामहतत्वं च इत्यर्थः तत्र श्रोत्रियत्व अव्रजनत्वे नियते अकामहतत्वं तु उत्कृष्यते इति प्रकृष्टसाधनत्वा अवगम्यते श्रोत्रियत्व अव्रजनत्वे नियते तदुभयमपि नियततया वर्तेते इत्यर्थः तत्र तरतमभावो नास्ति यथा पूर्वोक्तम् अकामहतत्वं तु उत्कृष्यते अकामहतत्वं प्रत्येकं भूमौ उत्कृष्ट अपकृष्टभावं प्राप्नोति तथा च पूर्वपूर्वतन भूमौ अपकृष्यते उत्तरोत्तरभूमिषु उत्कृष्यते तत्र श्रोत्रियत्व अव्रजनत्वे नियते अकामहतत्वं तु उत्कृष्यते इति प्रकृष्टसाधनता अवगम्यते तस्य अकामहतत्वप्रकर्षतः च उपलभ्यमानः श्रोत्रियप्रत्यक्षः ब्रह्मणः आनन्दः तस्य अकामहतत्वप्रकर्षतः अत्यन्तं प्रकृष्टतां यदा गच्छति तदानीम् अकामहतत्वं तदानीं तत्र उपलभ्यमानः श्रोत्रियप्रत्यक्षः श्रोत्रियः यः वर्तते तेन प्रत्यक्षीक्रियते ब्रह्मणः आनन्दः परब्रह्मण आनन्दः यस्य परमानन्दस्य मात्रैकदेशः एतस्यैव आनन्दस्य अन्यानि भूतानि मात्रामुपजीवन्ति इति श्रुत्यन्तरात् स एषः आनन्दः यस्य मात्रा समुद्राम्भसैव विपृट् प्रयुभक्ता यत्र एकतां गता स एष परमानन्दः स्वाभाविकः अर्थात् लौकिकानन्दाः इदानीम् उक्तरीत्या सर्वेऽपि आनन्दाः तत्र सातिशयाः तादृशानां सर्वेषामपि आनन्दानां मूलभूतः यः आनन्दः भवति मात्रैकदेशः एकदेश ते सर्वेऽपि आनन्दाः अस्य ब्रह्मानन्दस्य एकदेशाः भवन्ति अतः एतस्यैव आनन्दस्य अन्यानि भूतानि मात्रामुपजीवन्ति लेशमात्रम् अनुभवन्ति इत्यर्थः तथा च लौकिकानन्दानां सर्वेषामपि लेशमात्रत्वं ब्रह्मानन्द आनन्देन सह अतः इति श्रुत्यन्तरात् स एष आनन्दः यस्य मात्रा समुद्राम्भसैव विपृट् प्रयुभक्ता अर्थात् समुद्राम्भसः तत्र एकः बिन्दुः यदि तत्र बहिरायाति तदानीं तस्य यादृशपरिमाणत्वं तादृशपरिमाणत्वं लौकिकानन्दस्य इत्यर्थः तथा च प्रयुभक्ता तद्वत् प्रयुभक्ता यत्र एकतां गता स एष परमानन्दः स्वाभाविकः अनन्तरं यत्र पुनः यद्रूपं प्राप्य तत्र एकतां गच्छति समुद्राम्भस्यैव तदेव परमानन्दः स्वाभाविकः स च आनन्दः स्वाभाविकः न तु सोपाधिकः अतः अद्वैतत्वाद् आनन्दिनोश्च अविभागो अत्र अर्थात् यदा तु ब्रह्मज्ञानं ब्रह्मसाक्षात्कारः भवति तदानीम् अहमेव ब्रह्मैव इति यदा सः चिन्तयति तदानीं
अद्वैतत्वात् तदानीं तु भेदो नास्ति। यः आनन्दी वर्तते यश्च आनन्दः, तयोः इदानीं भेदो नास्ति। अप्रविभक्तत्वादेव तत्र अविभागो अत्र विभागः नैव भवति इत्यतः स एव ब्रह्मज्ञानी परमानन्दस्वरूपं प्राप्नोति। अतः स एव तदानन्दरूपो भवति। तदेतत् मीमांसाफलमुपसंह्रियते। एवं रूपेण विचारस्य मीमांसायाः फलं किम् इति उपसंहारः क्रियते। स यश्चायं पुरुषे इति। स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवंवित् इत्यादि। स यश्चायं पुरुषे इति। सः यश्च अयं पुरुषे यश्च असौ आदित्ये स एकः इत्युक्ते एवं आनन्दस्य परमोत्कृष्टत्वं प्रतिपाद्य इदानीम् उपसंहारः क्रियते। स यश्चायं पुरुषे इति। स यश्चायं पुरुषे इत्युक्ते सः यः अयं पुरुषे, सः यः नाम ईदृश आनन्दरूपः यः आत्मा, सः पुरुषे। पुरुषे नाम पुरुषे कुत्र वर्तते? यो गुहायां निहितः परमे व्योम्नि आकाशादि कार्यं सृष्ट्वा अन्नमयान्तं तदेव अनुप्रविष्टः स यः इति निर्दिश्यते। तथा च अत्र सः यः इत्यनेन किं निर्दिश्यते? यः परमे व्योम्नि आकाशादि कार्यं सृष्ट्वा अन्नमयान्तं तदेव अनुप्रविष्टः इत्युक्ते बाह्य जगत् सर्वमपि आकाशादिकं सृष्ट्वा अनुप्रविष्टः यः, सः अत्र निर्दिश्यते। अर्थात् यः हृदयगुहायाम् उपलभ्यते सः परमात्मा अत्र यः इत्यनेन निर्दिश्यते। कोऽसौ अयं पुरुषे? कः अस्ति अस्मिन् पुरुषे? यश्च असौ आदित्ये। आदित्ये यः वर्तते देवतारूपेण स एव अत्रापि वर्तते। तयोरुभयोरपि एकत्वमित्यर्थः। यः परमानन्दः श्रोत्रियप्रत्यक्षः, यश्च परमानन्दरूपः स्वयम् आनन्दरूपः, केवलैः श्रोतृभिः तत्र श्रोत्रियैः प्रत्यक्षीक्रियमाणः आनन्दरूपः, निर्दिष्टः यस्य एकदेशं ब्रह्मादीनि भूतानि। यस्य एकदेशं नाम यस्य परमानन्दस्य एकदेशमनुभवन्ति सर्वाणि इतराणि भूतानि, सुखार्हाणि उपजीवन्ति। स यश्च असौ आदित्ये इति निर्दिश्यते। तथा च तादृशपरमानन्दः आदित्ये उपलभ्यते, आदित्येऽपि वर्तते। तयोरुभयोरपि अभेदः इत्यर्थः। इत्युक्ते तस्य आनन्दरूपस्य परब्रह्मणः सर्वव्यापकत्वं, सर्वत्र उपलभ्यमानत्वं, हृदयगुहायाम् उपलभ्यमानत्वं, तस्य च उपलभ्यमानस्य तत्र आदित्यमण्डले विद्यमानस्य परब्रह्मणा साकम् अभेदः इत्येतद् उभयमपि अत्र प्रतिपाद्यते। एको भिन्नप्रदेशस्थ घटाकाश आकाशैकत्ववत्। स एकः नाम तयोरुभयोरपि एकत्वमित्यर्थः। यथा घटाकाशः महाकाशः, भिन्नप्रदेशस्थ घटाकाश आकाशैकत्ववत् अर्थात् अन्यत्र देशे घटाकाशो वर्तते, अन्यत्र देशे अपरः आकाशो वर्तते, उभयोरपि यथा एकत्वं तद्वदित्यर्थः। यतः आकाशः एकः तस्य उपाधिभेदेन भेदः, तथा च उपाधिभेदेन भेदत्वं प्राप्तवताम् आकाशानां यथा वस्तुतः अद्वैतत्वं, तद्वदेव अनयोः नाम हृदयगुहायाम् आदित्यमण्डले च उपलभ्यमानस्य परमात्मनः अपि एकत्वम्। ननु तन्निर्देशे स यश्चायं पुरुषे इत्यविशेषतो अध्यात्मं न युक्तो निर्देशः। यश्चायं दक्षिणे अक्षन्निति तु युक्तः प्रसिद्धत्वात्। शङ्कते ननु तन्निर्देशे यदि आदित्यमण्डलस्थ परमात्मनः निर्देशः यदि अत्र कृतः तर्हि स यश्चायं पुरुषे इति अविशेषतः अध्यात्मं न युक्तः निर्देशः। तत्र स यश्चायं पुरुषे इति अविशेषतः समानतः किमर्थम् अध्यात्मम् अत्र निर्दिश्यते? यश्चायं दक्षिणे अक्षन् इति तु युक्तः, अर्थात् यश्चायं दक्षिणे अक्षन् इत्यादि तत्र श्रुतयः श्रुताः, तत्र सूर्यमण्डले श्रूयमाणस्य परमात्मनः अभेदः प्रतिपाद्यते। तदेव अत्र उक्तं स्यात्, न पराधिकारात् तत्र निराक्रियते। अत्र परब्रह्मणः अधिकारः नाम तत्र यो वेदनिहितं गुहायाम् इति वा सत्यं ज्ञानमनन्तं ब्रह्म इति वा सर्वत्रापि परब्रह्मणः एव अधिकारः अत्र प्रवर्तते इत्यतः अस्मिन् परब्रह्मणः एव इदं प्रकरणम् इत्यतः तस्यैव अत्र अनुकर्षः इत्यर्थः।
परो हि आत्मा अत्र अधिकृतः। अत्र अधिकृतः नाम कस्य अधिकारः प्रवर्तते इति चेत् परस्य आत्मनः। अदृश्ये अनात्मे अनिरुक्ते अनिलयने भीषास्माद् वातः पवते सैषानन्दस्य मीमांसा भवति इत्यत्र सर्वत्रापि परमात्मस्वरूपस्य आनन्दस्यैव अत्र निरूपणं क्रियमाणं वर्तते। न हि एकस्माद् अप्रकृतः युक्तः निर्देष्टुं परमात्मविज्ञानं च विवक्षितम्। न हि अकस्मात् इति, न हि अकस्माद् अप्रकृतः अर्थात् अप्रकृतः यः दक्षिणे चक्षुषि विद्यमानस्य परमात्मनः अत्र पुरुषरूपस्य अत्र व्याख्यानं नैव युक्तं कुतः अप्रकृतः सः। तथा च न हि अकस्मात् अप्रकृतो युक्तः निर्देशुं परमात्मविज्ञानं च विवक्षितं। तत्र विवक्षितं किं परमात्मविज्ञानं तदेव अत्र वक्तव्यम्। अतः हृदयगुहायां हार्दाकाशे तस्य परमात्मनः उपलब्धिस्थानमुच्यते। तादृशस्य परमात्मनः एव अत्र ग्रहणं युक्तं, न तु दक्षिणे अक्षन् इति ग्रहणम्। तस्मात् पर एव निर्दिश्यते स एक इति। अतः परमात्मनः यस्य प्रकृतस्य परमात्मनः एव अत्र ग्रहणं क्रियते स एकः इति। ननु आनन्दस्य मीमांसा प्रकृता तस्यापि फलमुपसंहर्तव्यम्। इदानीम् आनन्दमीमांसा या उक्ता इदानीं स एको ब्रह्मणानन्दः इति पर्यन्तं या मीमांसा यः विचारः कृतः तस्यापि फलम् उपसंहर्तव्यं। तस्याः फलं किमिति इदम् उपसंहारः कर्तव्यः। अभिन्नः स्वाभाविकः आनन्दः परमात्मैव न विषयविषयसम्बन्धजनितः इति। अर्थात् अत्र तस्य उपसंहारः अपि कर्तव्यो वर्तते। तर्हि कर्तव्यं चेत् हृदयगुहायां उपलभ्यमानस्य परमात्मनः एव ग्रहणम् अत्र कर्तव्यं वर्तते। कुतः अभिन्नः स्वाभाविकः आनन्दः परमात्मा एव न विषयविषयसम्बन्धजनितः इति। भौतिकानन्दः या भवति लौकिकानन्दः या भवति विषयविषयसम्बन्धजन्यः सः अत्र न वर्तते। नाम ब्रह्मानन्दस्य तादृशत्वं नास्ति इति निषेधार्थम् अपि च अनयोरुभयोरपि अभेदः अपि प्रतिपादनीयः। अभिन्नः स्वाभाविकश्च आनन्दः ब्रह्मणः परमात्मा एव न विषयविषयसम्बन्धजनितः। अयमानन्दः परमात्मानन्दः न विषयविषयजनितः आनन्दः इति वक्तव्यमस्ति। ननु तदनुरूपः एवायं निर्देशः स यश्चायं पुरुषे यश्चासावादित्ये स एक इति भिन्नाधिकरणस्थविशेष उपवर्देन। नाम ननु तदनुरूप एव अयं निर्देशः। तर्हि तदनुरूप नाम तादृशफलसङ्कीर्तनं यदि कर्तव्यमस्ति तदनुरूप एव अत्र वर्णनमपि अस्ति खलु। स यश्चायं पुरुषे यश्चासावादित्ये स एक इति भिन्नाधिकरणस्थविशेषोपमर्देन। अर्थात् यद्यपि भिन्नभिन्न अधिकरणे वर्तमानत्वेन अनुभूयन्ते चेदपि तेषां भेदो नास्ति इति तादृशभेद उपमर्देन निषेधपुरस्सरं तयोः तेषाम् अभेदः प्रतिपाद्यते। अत्र तदेव प्रतिपादितं खलु इति। तदानीम् उच्यते ननु एवमपि आदित्यविशेषग्रहणम् अनर्थकम्। नाम यदा पूर्वम् एतादृश आनन्दमीमांसायाः फलोपसंहारः अत्र कर्तव्यः तथा च तदिदानीं साध्यते वा इति चेत् तदनुरूपतया एव अत्र इदानीं स यश्चायं पुरुषे इति भिन्नाधिकरणस्थ प्रतिषेधपुरस्सरं तेषाम् अभेदप्रतिपादनेन तदेव उच्यते अत्र इति सिद्धान्तेन उच्यते। ततः परं पूर्वपक्षिणा आक्षिप्यते ननु एवमपि आदित्यविशेषग्रहणम् अनर्थकम्। तर्हि किमर्थम् आदित्यस्य विशेषतया अत्र ग्रहणं कृतम्? आदित्यविशेषग्रहणस्य अनर्थक्यं खलु इति प्रश्नः। तदानीं निराक्रियते न अनर्थकम्। नाम उत्कर्षप्रत्यायनद्वारा तदपोहप्रयोजनकत्वात् आदित्यग्रहणं न अनर्थकम्। अर्थात् आदित्यग्रहणं कुतः कृतं तर्हि अत्र इति इदानीम् आक्षेपः क्रियते। तथा च उत्कर्षप्रत्यायनद्वारा उत्कर्षः ज्ञापनीयो वर्तते। तथा च तदपोहप्रयोजनकत्वात् इत्युक्ते अन्येषां तत्र उत्कृष्टत्व अपोहः कर्तव्यो वर्तते। इत्येवं रूपेण तत्र उत्कृष्टत्वम् अनन्तरम् अन्येषाम् उत्कृष्टत्व अपोहः इति उभयं कर्तव्यमस्ति इति कृत्वा न अनर्थक्यम्। कथं तदेव उच्यते उत्कर्ष अपकर्ष अपोहार्थत्वात्। उत्कर्षस्य अपकर्षनिरूपकत्वात् उत्कर्षापोहे निकर्षापोहेऽपि भवतीति मत्वा निकर्षापोहः अपि आदित्यग्रहणप्रयोजनत्वेन उक्तः। अर्थात् उत्कर्ष अपकर्षयोः अपोहः अत्र कर्तव्यः। आदित्यस्य उत्कर्षः आदित्य विद्यमानपरमात्मनः तत्र उपलभ्यमानस्य उत्कर्षः वा निकर्षो वा
तत्र अपोहः कर्तव्यः। सर्वेषामपि आनन्दानाम् एकत्वं प्रतिपादनीयमस्ति। तस्यैव ब्रह्मरूपस्य आनन्दस्यैव मात्राम् उपजीवन्ति इति श्रुत्युक्तप्रकारेण सर्वेषामपि आनन्दानां मूलस्वरूपं तु ब्रह्मानन्द एव इति वक्तव्यमस्ति इति कृत्वा भिन्नाधिकरणस्थ आनन्दस्यापि ग्रहणं कृतम्। एतावता तस्य भिन्नाधिकरणस्थत्वं निषिध्यते इत्यर्थः। तदेव अत्र उच्यते द्वैतस्य हि मूर्तामूर्तलक्षणस्य परः उत्कर्षः सवित्रभ्यन्तर्गतः सचेत् पुरुषगतविशेषोपमर्देन परमानन्दमपेक्ष्य समो भवति न कश्चिद् उत्कर्ष अपकर्षो वा तां गतिं गतस्य इत्यभयं प्रतिष्ठां विन्दते इत्युपपन्नम्। अर्थात् द्वैतस्य हि मूर्तामूर्तलक्षणस्य द्वैतस्य तत्र उत्कर्षः सवित्रभ्यन्तर्गतः सचेत् पुरुषगतविशेषोपमर्देन परमानन्दमपेक्ष्य समो भवति न कश्चिदुत्कर्षः अपकर्षो वा तां गतिं गतस्य इत्यभयं प्रतिष्ठां विन्दते इत्युपपन्नम्। तथा च पूर्वम् अभयं प्रतिष्ठां विन्दते इति उक्तमासीत्। ब्रह्म साक्षात्कारेण सः अभयं प्राप्नोति, प्रतिष्ठां च प्राप्नोति इति। तथा च सर्वैरपि ब्रह्मज्ञानिभिः समः कश्चन आनन्दः प्राप्यते इति वक्तव्यम्। तदानीम् उत्कृष्ट उपाधिकस्य तत्र दृष्टान्तेन सोऽपि आनन्दः अनेन आनन्देन समः इति यदा प्रतिपाद्यते तदानीं सर्वोऽपि भेदः निरस्तीकृतो भवति। तदेव अत्र उच्यते द्वैतस्य हि मूर्तामूर्तलक्षणस्य परः उत्कर्षः सवित्रभ्यन्तर्गतः। तथा च सवितरि विद्यमानस्य परमात्मनः आनन्दः तत्र मूर्तामूर्तलक्षणस्य द्वैतस्य उत्कृष्टः आनन्दः भवति। तस्यापि आनन्दस्य उत्कृष्टत्वं निराकृत्य अस्य परमानन्देन साकं समत्वं यदा प्रतिपाद्यते तदानीं पुरुषगतविशेषोपमर्देन परमानन्दमपेक्ष्य समो भवति न कश्चिदुत्कर्षोपकर्षो वा तां गतिं गतस्य। तथा च ब्रह्मज्ञानावस्था नाम ब्रह्मरूपे अवस्थायां यः वर्तते तस्य कृते तादृश उत्कृष्ट अपकृष्ट आनन्दः नानुभूयते। नाम निरुपाधिकः कश्चन निरतिशयः कश्चन आनन्दः अनुभूयते। तादृशस्य आनन्दस्य उपमापि नास्ति, एवमेव तरतमभावोऽपि नास्ति, समः आनन्दः सः इति तत्प्रतिपादनाय अत्र आदित्यमण्डलस्थ परमात्मनः अपि ग्रहणम् अत्र प्रदर्शितमस्ति। तथा च सर्वेषामपि आनन्दानां नाम ब्रह्मानन्दः यः वर्तते तत्र निरतिशयत्वं सातिशयत्वं नास्ति। तावत्पर्यन्तं प्राप्यमाणानां सर्वेषामपि आनन्दानां लौकिकानां हिरण्यगर्भपर्यन्तानाम् आनन्दानां सर्वेषामपि सातिशयत्वं वर्तते। किञ्च एतेषां सर्वेषामपि आनन्दानां वस्तुतः मूलस्वरूपं तु ब्रह्मानन्द एव इति प्रदर्शनाय इति उपपन्नम्। अस्ति नास्ति इति अनुप्रश्नो व्याख्यातः। एतावत्पर्यन्तं किं प्रतिपादितमिति चेत् प्रथमः प्रश्नः समाहितः। प्रथमः प्रश्नः कः? तत्र ब्रह्म अस्ति न वा इति। तत्र अस्तीत्येवोपलब्धव्यः इति अग्रे उक्तमासीत्। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति इत्यत्र प्रथमः प्रश्नः पृष्टः। तथा च ब्रह्म अस्ति इति यदि जानन्ति तदानीं सः अपि सन् भवति। यदि असद् इति चिन्तयन्ति तदानीं तेऽपि असन्तः भवन्ति इत्युक्तमासीत्। तत्र इदानीं तस्य प्रश्नस्य नाम ब्रह्म अस्ति न वा इति प्रश्नस्य ब्रह्म अस्ति इति प्रतिपादयितुं नानाविधतया उपपादनं कृतम्। कथम्? अस्ति नास्ति इति अनुप्रश्नो व्याख्यातः। त्रिविध अनुप्रश्नाः पृष्टाः। ब्रह्मणः अस्तित्वनास्तित्वविषयकः एकः प्रश्नः। द्वितीयं तावत् विदुषां तत्र प्राप्त्यप्राप्तिविषयकः द्वितीयः प्रश्नः। अविदुषां ब्रह्मप्राप्ति अप्राप्तिविषयकः तृतीयः प्रश्नः इति। तत्र इदानीं प्रथमः प्रश्नः समाहितः। कार्यरसलाभ प्राणन अभयप्रतिष्ठा अभयदर्शन उपपत्तिभ्यः। तर्हि ब्रह्म अस्त्येव इति कैः उपपत्तिभिः इदानीं प्रतिपादितमिति चेत् कार्य रसलाभ प्राणन अभयप्रतिष्ठा अभयदर्शन इति उपपत्तिभ्यः एतेभ्यः उपपत्तिभ्यः अस्त्येव तदाकाशादिकारणं ब्रह्म। आकाशादिकारणं यद्ब्रह्म सर्वजगदुपादानभूतं यद्ब्रह्म तदस्त्येव इति अस्ति नास्ति इति विषयकसंशयस्य निवारणपुरस्सरम् अपाकृतः अनुप्रश्नः एकः। प्रथमः अनुप्रश्नः अपाकृतः समाहितः।
द्वौ अन्यौ अनुप्रश्नौ विद्वदविदुषोः ब्रह्मप्राप्ति अप्राप्ति विषयौ इतोपि प्रश्नद्वयं वर्तते तत् विद्वद्भिः ब्रह्म प्राप्यते न वा अविद्वद्भिः ब्रह्म प्राप्यते न वा इति प्रश्नद्वयम् तत्र विद्वान् समश्नुते न समश्नुते इति अनुप्रश्नः अन्त्यः तथा च विद्वान् प्राप्नोति न वा इति तृतीयः प्रश्नः तदपाकरणाय उच्यते तथा च तस्य निराकरणाय विद्वान् नाम तस्य संशयस्य निराकरणाय उच्यते मध्यमः अनुप्रश्नः अन्त्य अपाकरणादेव अपाकृतः इति तदपाकरणाय नयत्यते तथा च अविद्वान् ब्रह्म प्राप्नोति न वा इति यः प्रश्नः वर्तते स च मध्यमः प्रश्नः तस्य मध्यमस्य प्रश्नस्य समाधानोत्तरं न दीयते कुतः तृतीयेन तार्तीयस्य प्रश्नस्य समाधानेनैव मध्यमस्यापि प्रश्नस्य समाधानं प्राप्यते इत्यतः मध्यमः अनुप्रश्नः अन्त्य अपाकरणादेव विद्वान् समश्नुते न वा इति तस्य संशयस्य अपाकरणद्वारा एव अपाकृतो वेदितव्यः अतः तदपाकरणाय न यत्यते मध्यमस्य संशयस्य नाम द्वितीयस्य अनुप्रश्नस्य समाधानार्थं न यत्यते स यः कश्चिदेवं यथोक्तं ब्रह्म उत्सृज्य उत्कर्ष अपकर्षम् अद्वैतं सत्यं ज्ञानमनन्तम् अस्मीत्येवं वेत्ति इत्येवं वित् अग्रे मन्त्रः अनुवर्तते स य एवं वित् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामते एतं प्राणमयमात्मानमुपसङ्क्रामते एतं मनोमयमात्मानमुपसङ्क्रामते एतं विज्ञानमयमात्मानमुपसङ्क्रामते एतमानन्दमयमात्मानमुपसङ्क्रामते तदप्येष श्लोको भवति इति तत्र एवम् उपसङ्क्रमणश्रुतिः इदानीं श्रूयते उपसङ्क्रमणं नाम किम् इति अग्रे विस्तृततया विचार्यते स एव अन्तिमः विचारः भवति अत्र विस्तृततया विचारितः तथा च उपसङ्क्रमणस्य अर्थः कः इति अग्रे ज्ञायते ततः प्राक् इदानीं किमुच्यते स य एवं वित् एवं यः जानाति इत्यर्थः एवं नाम कोऽर्थः स यः कश्चित् एवं यथोक्तं तथा पूर्वोक्तं ब्रह्म उत्सृज्य उत्कर्ष अपकर्षम् अद्वैतं सत्यं ज्ञानमनन्तम् अस्मि इत्येवं वेत्ति इत्येवं वित् अर्थात् तत्र संशयविषयी भूतब्रह्म यद्वर्तते तदुत्सृज्य अथवा पूर्वोक्त सातिशय आनन्दरूपस्य तत्परित्यज्य उत्कर्ष अद्वैतं सत्यं ज्ञानमनन्तम् अहमस्मि इति यः चिन्तयति यः जानाति सः एवं वित् इति शब्देन उच्यते तथा च एवं शब्दस्य प्रकृतपरामर्शार्थत्वात् एवम् इत्युक्ते अर्थः प्रकृत परामर्शः एवं शब्देन क्रियते तथा च प्रकृतं यद्ब्रह्म तद्यः जानाति सत्यज्ञानानन्तलक्षणम् इत्यर्थः तदेव अत्र प्रकृतमस्ति तादृशब्रह्म यः जानाति कथं जानाति अहं त्वेन जानाति नाम अहमस्मि तदेव ब्रह्म अहमस्मि इति यः जानाति इत्यर्थः सः किं नाम सः किं भवति इति चेत् अस्माल्लोकात् प्रेत्य नाम अस्मात् लोकात् गत्वा अयं लोकः कथमस्ति दृष्टादृष्ट इष्टविषयसमुदायो हि अयं लोकः तस्य लोकस्य स्वरूपं प्रतिपादयन्ति दृष्ट अदृष्ट इष्टविषयसमुदायः कानिचन दृष्टफलानि भवन्ति कानिचन अदृष्टफलानि भवन्ति कानिचन इष्टफलान्यपि भवन्ति इत्येवं दृष्टादृष्ट इष्ट विषयसमुदायः केचन विषयाः एवं भवन्ति अत्र तथा च एतादृशविषयसमुदायः समूहरूपः यः अयं लोकः तस्मात् नाम अस्मात् इत्यर्थः तादृशात् अस्मात् लोकात् प्रेत्य नाम प्रकृष्टम् इतः गत्वा इत्यर्थः प्रकृष्टम् इतः नाम इण् गतौ धातौ गत्वा इत्यर्थः प्रत्यावृत्य निरपेक्षो भूत्वा इतं यथा व्याख्यातम् अन्नमयम् आत्मान उपसङ्क्रामति पूर्वं यथा व्याख्यातं तादृश अन्नमयम् आत्मानम् उपसङ्क्रामति सः अहमेव ब्रह्म इति विज्ञाय इत्यर्थः कथं विषयजातम् अन्नमयात् पिण्डात्मनः व्यतिरिक्तं न पश्यति नाम एकैकं कोशं सः उपसङ्क्रामति प्रथमं सः कथं चिन्तयति इत्युक्ते अहम् एतस्मात् पिण्डात् अभिन्नः विषयजातं
अन्नमयात् पिण्डात्मनः नाम इदानीं यः आत्मा वर्तते सः अन्नमयः अस्मिन् स्तरे सः पिण्डात्मनः व्यतिरिक्तं तादृशपिण्डात्मनः नाम अन्नमयात् आत्मा यः वर्तते तस्मादपि अहं न भिन्नः इति पश्यति सर्वं स्थूलभूतम् अन्नमयमात्मानं पश्यति इत्यर्थः अर्थात् स्थूलभूतानि यानि भवन्ति अन्नमयानि तत्र सर्वत्रापि आत्मभावं प्राप्नोति सः कुतः सर्वात्मभावं प्राप्नोति इत्युक्ते सकलचराचरपदार्थेषु सः आत्मत्वं प्राप्नोति आत्मत्वभावं प्राप्नोति इत्येव अर्थः अतः अन्नमयमात्मानं परित्यज्य सः न तिष्ठति अपि तु तत्रापि आत्मत्वं चिन्तयति ततो अभ्यन्तरम् एतं प्राणमयं सर्वान्नमयात् आत्मस्थम् अविभक्तम् एवमेव अग्रे गत्वा ततः अभ्यन्तरं ततः अन्तर्वर्ती प्राणमयमात्मानं सः सर्व अन्नमयात्म आत्मस्थं नाम सर्वेषु अन्नमयेषु आत्मरूपेण विद्यमानं प्राणमयं नाम तद् आधारभूतमित्यर्थः अन्नमयानां सर्वेषामपि आधारभूतः यः प्राणमयः तस्यापि आत्मस्थम् अविभक्तं सः स्वात्मत्वेन चिन्तयति अथ एतं मनोमयं विज्ञानमयम् आनन्दमयम् आत्मानोपसङ्क्रामति एवमेव विज्ञानमयं मनोमयम् उपसङ्क्रामति अनन्तरं विज्ञानमयम् उपसङ्क्रामति एवमेव आनन्दमयम् उपसङ्क्रामति अथ एवंविद अदृश्ये अनात्मे अनिरुक्ते अनिलयने अभयं प्रतिष्ठां विन्दते अनन्तरं किं सः एतादृशे ब्रह्मणि एवम् आनन्दमयमात्मानोपसङ्क्रामति तदप्येष श्लोको भवति इत्यस्ति तर्हि ततः परं किम् इति चेत् यः परमानन्दरूपः अदृश्यः अनात्म्यः अनिलयनः अनिरुक्तः इत्यादि विशेषणविशिष्टः यः आत्मा परः आत्मा तत्र सः अभयं प्रतिष्ठां विन्दते तत्र सः प्रतिष्ठति प्रतिष्ठां प्राप्नोति इति एतत् अयम् उपनिषत् अर्थः इदानीं कः प्रश्नः इति चेत् तत्रैतच्चिन्त्यम् अत्र चिन्त्यं किञ्चित् वर्तते विचारणीयं किञ्चिदस्ति किं तत् कोऽयम् एवं वित् कथं वा सङ्क्रामति इति अत्र एवं वित् इति शब्देन कः प्रतिपाद्यते उपसङ्क्रमणं च कथं नाम सङ्क्रामति इत्युक्तं तस्य अर्थः कः नाम कथं वा सङ्क्रमणं भवति एवं वित् इति शब्देन कः सः तादृशः उच्यते यः एवं वित् इत्यनेन इति प्रश्नद्वयम् तदिदानीं चिन्तनीयमस्ति तत्रैतच्चिन्त्यं कोऽयम् एवं वित् कथं वा सङ्क्रामति इति किं परस्मादात्मनः अन्यः सङ्क्रमणकर्ता प्रयुभक्तः उत स एव इदानीं सङ्क्रमणं नाम कोऽर्थः यथा जलूका एकस्मात् अपरं गच्छति तदेव सङ्क्रमणम् इत्युच्यते एकस्मात् ग्रामात् अपरं ग्रामं गच्छामः तदानीं सङ्क्रमणम् इत्युच्यते सङ्क्रमति तर्हि सङ्क्रमणकर्ता इदानीं सङ्क्रमणकर्ता कः सङ्क्रमते किं परस्मादात्मनः अन्यः सङ्क्रमणकर्ता तर्हि परमात्मा यः वर्तते तस्य तु सङ्क्रमणं वक्तुं न शक्यते इत्यतः तद्भिन्नः कश्चन सङ्क्रमणकर्ता अत्र स्यात् तर्हि सः उच्यते वा प्रयुभक्तः उच्यते उत स एवेति अथवा परमात्मा एव उपसङ्क्रमते इत्युच्यते वा परमात्मनः एव सङ्क्रमणम् उच्यते वा तद्भिन्नस्य जीवस्य उच्यते वा किं ततः यदि अन्यस्य श्रुतिविरोधः यदि अस्मात् ब्रह्मणः अन्यः कश्चन सङ्क्रमणकर्ता वर्तते इति यदि उच्येत तदानीं श्रुतिविरोधः स्यात् का सा श्रुतिः तत् सृष्ट्वा तदेवानुप्राविशत् अन्यो असौ अन्यो अहमस्मीति न स वेद एकमेवाद्वितीयं तत्त्वमसि इत्यादि अभेदबोधकानां श्रुतीनां विरोधः स्यात् कुतः ब्रह्मभिन्नः कश्चन अन्यः नास्तीति श्रुतीनां तात्पर्यं तत् तात्पर्यलिङ्गैः अवधृतं वर्तते तादृशस्य अर्थस्य विरोधः स्यात् अनेन केन यदि परमात्मभिन्नः कश्चन अत्र सङ्क्रमणकर्ता अस्ति इति यदि स्वीक्रियेत अथ स एव आनन्दमयम् आत्मान उपसङ्क्रामति इति कर्मकर्तृत्वानुपपत्तिः अस्तु तर्हि परमात्मा एव सङ्क्रमणकर्ता इति स्वीकुर्मः यतः तत्त्वमसि इत्यादि अद्वैतप्रतिपादक अथवा अभेदबोधकवाक्यानां विरोधः भवति इति यदि उच्यते तर्हि तत्सृष्ट्वा तदेव नाम तत्र स एव आनन्दमय आत्मानोपसङ्क्रामति अर्थात् परमात्मा एव आनन्दमयमात्मानोपसङ्क्रामति नाम आनन्दमयमात्मानोपसङ्क्रम्य सः परमानन्दस्वरूपं प्राप्नोति इति आयाति कः प्राप्नोति ब्रह्मैव प्राप्नोति किं प्राप्नोति स्वं प्राप्नोति इति जातम् अतः स्वं स्वमेव प्राप्नोति इति न भवति
अर्थात् प्राप्तिरूपक्रियायाः कर्ता अनन्तरं प्राप्तेः यः विषयः तयोरुभयोरपि भेदः अपेक्षितः भवति। ग्रामः ग्रामं प्राप्नोति इति वा रामः रामं प्राप्नोति इति वा न भवति। अतः स्वयं ब्रह्मैव स्वस्य रूपं प्राप्नोति इति कथम्? अतः अथ स एव आनन्दमयम् आत्मानोपसङ्क्रामति इति उच्यते। सः नाम यः प्रकृतः आत्मा स एव आनन्दमयम् आत्मानोपसङ्क्रामति इति उच्यते। तदानीं कर्मकर्तृत्व अनुपपत्तिः, कर्मकर्तृविरोधः। एकस्यैव कर्मत्वम् एकस्यैव कर्तृत्वं विरुद्धमित्यर्थः। परस्यैव च संसारित्वं पराभावो वा। तदानीं यदि तथा स्वीक्रियेत तदानीं परमात्मनः एव संसारित्वप्रसङ्गः स्यात्, अथवा परमात्मनः एव अभावः अपि स्यात्। कुतः? स एव इदानीं जीवभावम् आपन्नः, तर्हि तद्भिन्नः कश्चन परमात्मा न वर्तते, तर्हि अनुग्राहकः कश्चन परमात्मा नास्ति इति जातम् अनीश्वरत्वप्रसङ्गः, परमात्मनैव अभावप्रसङ्गः। कृत्स्नतया सह जीवरूपेण इदानीं परिणमते इति स्वीकर्तव्यं भवति, अथवा परमात्मनः संसारित्वं वा स्वीकर्तव्यं भवति। नाम एतदुभयमपि स्वीकर्तव्यं भवति इत्यर्थः। यदि परमात्मा एव जीवरूपं प्राप्नोति इति उच्यते तदानीं परमात्मनः एव अभावप्रसङ्गः अथवा तस्यैव संसारित्वप्रसङ्गः, तत् सृष्ट्वा तदेवानुप्राविशत् इत्यत्र। यदि उभयथा प्राप्तः दोषः न परिहर्तुं शक्यते इति व्यर्था चिन्ता। एतदुभयमपि परिहर्तुमेव न शक्यते, नाम विकल्पान्तरं नास्ति, तृतीयः विकल्पः न वर्तते। यद्वा तस्य परमात्मनः एव तत्र उपसङ्क्रमणं वक्तव्यं, तदुच्यते चेत् उक्तदोषः संसारत्वप्रसङ्गः परमात्माभावप्रसङ्गः इति दोषद्वयं। यदि तन्नोच्यते तद्भिन्नतया तत्र कश्चन अन्यः उपसङ्क्रमणकर्ता इति यदि अन्यस्य कर्तृत्वम् उच्यते तदानीं कः दोषः? तत्र भेदः दोषः, अर्थात् तत्त्वमसि इत्यादि वाक्यानाम् अभेदबोधकवाक्यानां विरोधप्रसङ्गः। अतः इदानीम् अस्य संशयस्य परिहारः एव नास्ति, प्रश्नस्य परिहारः एव नास्ति इति कृत्वा चिन्ता एव व्यर्था स्यात्। तत् चिन्तनमेव, कः उपसङ्क्रमणकर्ता इति चिन्तनमेव व्यर्थम्। अथ अन्यतरस्मिन् पक्षे दोषप्राप्तिः तृतीये वा पक्षे अदुष्टे स एव शास्त्रार्थः इति व्यर्थैव चिन्ता न। अर्थात् अथ अन्यतरस्मिन् पक्षे, इदानीम् उभयोर्मध्ये अन्यतरस्मिन् पक्षे यस्मिन् कस्मिन्नपि वा पक्षे दोषः अस्त्येव इति कृत्वा तृतीये वा पक्षे अदुष्टे स एव शास्त्रार्थः। तर्हि तृतीयः कश्चन अस्ति वा विकल्पः? अस्ति चेत् स एव शास्त्रार्थः। पुनः किमर्थम् अत्र चिन्ता कर्तव्या? तत्र एतत् चिन्त्यम् इत्यनेन किमर्थं तत्र मीमांसायाः विचारस्य आरम्भः कर्तव्यः? तदानीमपि चिन्तायाः नाम विचारस्य व्यर्थता एव इति चेत् तदानीं सिद्धान्तेन उच्यते न। तन्निर्धारणेन अर्थवत्वात् सत्यं प्राप्तः न दोषः, सत्यं प्राप्तः दोषः न शक्यः परिहर्तुम् अन्यतरस्मिन् तृतीये वा पक्षे अदुष्टे अवधृते व्यर्था चिन्ता स्यात्, न तु सः अवधृतः इति तदवधारणार्थत्वात् अर्थवती एव एषा चिन्ता। अर्थात् सत्यं यदि तृतीयः विकल्पः कश्चन वर्तते स एव शास्त्रार्थः इति यदि निर्धारितः स्यात् तदानीं खलु विचारस्य व्यर्थत्वम्। इदानीं तादृशः कश्चन विकल्पः तृतीयः कश्चन अर्थः वर्तते वा इति न निर्धारितं, स एव शास्त्रार्थः इत्यपि न विचारितमस्ति तावत्, न निर्धारितमस्ति तावत्। अत एव अनिर्धारितत्वादेव इदानीं जिज्ञासा प्रवर्तते। निश्चिते विषये जिज्ञासा न भवति, अतः निश्चयो नास्ति अत्र। निश्चयः खलु जिज्ञासां प्रति प्रतिबन्धकः भवति। इदानीं प्रतिबन्धकः नास्ति, अतः न निर्धारितः इत्येतावता तत्र निर्धारणार्थं विचारः कर्तव्यो भवति, अतः विचारस्य वैयर्थ्यं नास्ति। तथा च तदवधारणार्थत्वात् अर्थवती एव एषा चिन्ता। अतः इदानीं सङ्क्रमणकर्ता कः इति विचारः सफलः, यतः तस्य तादृशकर्तृत्वं कुत्र वर्तते इति न निर्धारितमस्ति तावता। सत्यम् अर्थवती चिन्ता शास्त्रार्थ अवधारणार्थत्वात्। चिन्तयसि च त्वं न तु निर्णेष्यसि। अस्तु, अर्थवती चिन्ता सत्यं नाम एवं कः उपसङ्करणकर्ता, उपसङ्करणकर्तृत्वं कस्य इति तु चिन्तनीयमस्ति सत्यं। शास्त्रार्थ अवधारणार्थत्वात् अर्थात् शास्त्रस्य अवधारणं कर्तव्यम् इति उद्देश्यत्वात् सा चिन्ता सफला। किन्तु चिन्तयसि त्वं न तु निर्णेष्यसि। पूर्वपक्षी वदति भवता केवलं चिन्तनं कर्तुं शक्यते,
निर्णयस्तु भवता वक्तुं न शक्यते। कुतः? किन्न निर्णेतव्यम् इति वेदवचनं? तदानीं सिद्धान्ती पृच्छति, किं मया न निर्णेतव्यमिति वेदवचनमस्ति वा? किमर्थं मया न निर्णेतव्यमस्ति? किमर्थं मया निर्णेतुं न शक्यते? न। तदानीं पूर्वपक्षी वदति वेदवचनं तु नास्ति। कथं तर्हि? सिद्धान्ती पृच्छति, कथं तर्हि मया न निर्णेतुं शक्यते इति भवता उच्यते? बहुप्रतिपक्षत्वाद् एकत्ववादित्वं। तदानीं पूर्वपक्षी वदति इदं निर्णेतुमेव भवता न शक्यते। कुतः इति चेत् मया इदानीं विकल्पद्वयं प्रदर्शितं खलु। ब्रह्मविन्नस्य वा कर्तृत्वं वक्तव्यम् अथवा ब्रह्मणः एव वा वक्तव्यम्। उभयोरपि पक्षयोः दोषवत्वात् भवता अनयोः पक्षयोः कतरः समीचीनतरः इति भवता निर्णेतुं न शक्यते। कुतः? भवान् एकत्ववादी। एकत्ववादी चेत् ब्रह्मभिन्नस्य कस्यचन अनुपलम्बे कथं तर्हि तत्र अन्यस्य ग्रहणं न सम्भवति। तर्हि ब्रह्मणः एव इति उच्यते चेत् कर्मकर्तृविरोधः इति मया यदुपस्थापितः यः आक्षेपः आक्षिप्तः स तु निराकर्तव्यः, तत्तु निराकर्तुं न शक्यते। अतः उभयथापि भवतः पक्षे दोषः भवति। अतः बहुप्रतिपक्षत्वात् अर्थात् अन्ये सर्वेपि साङ्ख्या वा भवन्तु, नैयायिका वा भवन्तु अथवा नास्तिकाः वा भवन्तु, सर्वेपि बहुत्ववादिनः। केवलं त्वमेव एकत्ववादी अस्ति। अद्वैतवादी, अद्वैतवादिनामपि अद्वैतत्वम्। अद्वैतवादिनः तत्र बहवः न सन्ति, केवलम् अद्वैतिनः। आत्मनः अद्वैतं के साधयन्ति? केवलम् अद्वैतिनः। अन्ये सर्वेपि द्वैतमेव प्रतिपादयन्ति। तत् वैशेषिकशास्त्रं वा, न्यायशास्त्रं वा, साङ्ख्यशास्त्रं वा, सर्वाणि शास्त्राणि आत्मनः पुरुषबहुत्वं साधयन्ति, आत्मनः अनेकत्वं साधयन्ति। अतः सः पूर्वपक्षी वदति किमिति? बहुप्रतिपक्षत्वात्। प्रतिपक्षिणः सन्ति भवतः। अतः तद्विरुद्ध्य भवता इदानीम् आत्मनः एकत्वं प्रसाधनीयम्। आत्मनः एकत्वं प्रसाद्यापि अत्र उपसङ्क्रमणकर्तृत्वं तस्यैव ब्रह्मणः वक्तव्यम् इति एतत् सर्वं साहसमात्रम्। अतः बहुप्रतिपक्षत्वाद् एकत्ववादित्वम्। एकत्ववादी खलु, अत एव भवता न शक्यते। वेदार्थपरत्वाद् बहवो हि नानात्ववादिनः वेदबाह्यास्त्वत्प्रतिपक्षाः अतः मम आशङ्कां न निर्णेष्यसि इत्येतदेव मे स्वस्त्ययनं यत् माम् एकयोगिनम् अनेकयोगि बहुप्रतिपक्षमात्थ अतो जेष्यामि सर्वान् आरभे च चिन्ताम्। आचार्याः अत्यन्तं तत्र उत्साहेन क्रोधेन वदन्ति पूर्वपक्षिणं प्रति। नाम पूर्वपक्षी किं वदति? बहुप्रतिपक्षत्वाद् एकत्ववादित्वं वेदार्थपरत्वात् बहवो हि नानात्ववादिनः। नाम अपि च वेदार्थपरत्वात्, वेदस्य यः अर्थः तत्परतया भवान् व्याख्यानं करोति खलु, तदेव भवता कर्तव्यमस्ति। नानात्ववादिनः, बहवः नानात्ववादिनः विद्यन्ते, ते वेदबाह्याः, अपि च वेदबाह्यापि केचन सन्ति विज्ञानवादिनः, बौद्धाः अथवा जैनाः, तथा च वेदबाह्याः त्वत्प्रतिपक्षाः, ते तु नानात्ववादिनः त्वत्प्रतिपक्षभूताः ते। अतः मम आशङ्कां न निर्णेष्यसि। तथा च बहुप्रतिपक्षिणः वर्तन्ते लोके इति कृत्वा इदानीं भवता निर्णेतुमपि एव न शक्यते। यतः प्रथमं तन्निर्णेतव्यं खलु, अनन्तरं प्रश्नस्य उत्तरमपि वक्तव्यम्। इदं न सम्भवति, यतः बहुप्रतिपक्षत्वात्। तदानीम् आचार्याः वदन्ति न निर्णेष्यसि इत्येतदेव मे स्वस्त्येनम्। एतदेव मे स्वस्त्येनम् इत्यारभ्य वदन्ति। इदमेव मम मङ्गलं वर्तते। स्वस्त्येनमस्ति किमिति? स्वस्ति अयनं नाम तत्र कल्याणः पन्थाः। कुतः? यन्माम् एकयोगिनम् अनेकयोगि बहुप्रतिपक्षमात्थ। अर्थात् एकयोगिनं नाम एकत्ववादी अहमेव एकः अस्मि, यः एकत्ववादी अस्मि। अनन्तरम् अनेकयोगि बहुप्रतिपक्षमात्थ, अनेकत्ववादिनः ये भवन्ति तादृशाः बहवः विद्यन्ते इति यद्वर्तते तदेव मम कृते वस्तुतः कल्याणकरमस्ति। कुतः? यतः अहम् एकाकी सर्वान् जेष्यामि। एकत्ववादे एव सर्वासाम् उपनिषदां तात्पर्यं वर्तते। अत एव सर्वान् जेष्याम्यहम्। अत एव उच्यते अतो जेष्यामि सर्वान् आरभे च चिन्ताम्। मम तादृशसामर्थ्यं यत् श्रुतेः तात्पर्यं यद्वर्तते तदेव मया प्रतिपाद्यते इत्यतः मया
तत्र सुलभतया अन्येषाम् उपरि विजयः मया प्राप्यते। अत एव जेष्यामि सर्वान्। उपनिषत् तात्पर्यभूत भूतमेव प्रतिपाद्यते मया इति कृत्वा मम तादृशं सामर्थ्यमस्ति, अतो जेष्यामि सर्वान् आरभे च चिन्तां। तथा च अत्र चिन्ताम् आरभे इति ते अत्यन्तं दृढतया तत्र विश्वासेन एवं कथयन्ति। अग्रिमभागं सोमवासरे पश्यामः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।